मूले तत्र स्थितो ब्रह्मा मध्ये मातृगुणा स्मृताः कक्षोपसागरासर्वेदोऽसद्वीपामसुन्दरः यभैर्नमो नमः अमृतं वै प्राणामृतमापः प्राणानेव यथास्थानमपक्वैति स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु नमस्कारं चेसि गणपतिनिधिसेवितं कपित्थ महागणाधिपतये नमः धूपमाघ्रापयामि साध्यमेकार्थ संयुक्तं मन्नाचमनीयं समर्पयामि नैवेद्यम् नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव देवी सरस्वती बाजे भर्वाजनीपति धीनामपि प्रियवतु सप्तमेव तितवनापनन्तो यत्र धीरामन सावाचं विकृञ्चन्ति महालक्ष्मी आवाहयामि स्थापयामि ओम सप्तमे वतितोपनापनं तोयत्रधीरामन सावाचमकृत नत्रासखा आय सख्यान जानते भर्तृषां लक्ष्मीर्नेहताधिवाचि श्री महालक्ष्मीमावाहयामि स्थापयामि ओं गौरीमि माय सरलान द्वीपेकल्पकपाटिका परिवृते श्रीगणक दुर्गां भादेव्यै नमः आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः ध्यायामि कनकदुर्गां वारि प्रतिमधिग्रहं समर्पयामि ओम् अश्वपूर्वामृतमध्यामस्तिनाथ प्रबोधिनी श्रियं देवेमभक्वये श्रीर्मादेवेषुतां श्रीमहात्रिपुरसुन्दरी स्वरूपिणी श्री महालक्ष्मी देवी नमः नवरत्नगजित सिंहासनार्थं पुष्पं समर्पयामि हिरण्यभ्राकारा मार्द्रान्तलं तेयं तृप्तां तर्पयन्तीं पद्मे सदां मद्दवर्णां कामिह भक्तये श्रियं आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः पादयोः पाद्यं समर्पयामि ज्येष्ठावलक्ष्म्यर्नाशयाम्यहम् अभूतमथमर्धञ्च दर्भा निर्मितमे गृहात् आवाहितेभ्यः सर्वेभ्यो देवेभ्यो नमः हस्तयोः अर्घ्यं ॐ आबोहिष्ठामयो भवस्थानभूर्जे तथातन कलशमिदानुस्वतस्वृष्टिज्याय नमः क्रोधाकाराङ्कुशोज्ज्वलाय नमः मनोरूपेच्छुगुन्दाय नमः पञ्चतन्मात्रसाधिकाय नमः निजारुणप्रभापूर्वमचिद्ब्रह्माण्डमण्डलाय नमः चम्पक पद्मशंभवे ब्रह्मां भजस्व पद्माक्षी
चंद्र सूर्याग्नि सर्वाभाम महालक्ष्मीम उपास्महे धनमग्निर्धनं वायुर्धनं सूर्योधनं पशुः धनमिन्द्राबृहस्पतिर्वरुणं धनमश्रुते वैदतेय सोमं विभतोमं विभदुत्रः सोमं धनस्य सोमे नामख्यं ददातु सोमिनी नक्रोधो न जमासर्जं नलभुवना शुभामतिः भवन्ति कृतपुण्यानां भक्तानां देशोवक्तं जपेत् सदा वर्षं दुदेवभावरिदिवो अभ्रस्य प्रवहन् सर्वबीजान् यव ब्रह्मज्योतिः पद्मप्रिय भक्तिनिवृत्तास्ते पद्मालये पद्मधराजदाक्षे विश्वप्रजा विष्णुमनो नगोले तत्पारपद्मो मयि सन्नद च व्यास जातांजलिश्रवाणां च हृदय सत्ये प्रतिष्ठितः अथर्ववितम्य गोपाय आनन्दगोपूरनिराजनं दर्शयामि निराजनानं सर्वशुद्ध आचमनीयं समर्पयामि लक्ष्मीराष्ट्रस्य महादेव हर ॐ जातमत्सरस्यायतनौ आयतनमान् भवति एवं वेद आत्मप्रदक्षिणनमस्कारान् समर्पयामि छत्रजाम छत्रं धारयामि कामराभ्यां विजयामि नृत्यं दर्शयामि गीतं श्रावयामि वाद्यं घोषयामि अश्वानारोपयामि शकटानारोपयामि समस्त राजोपचार भक्त्योपचार शक्त्योपचार पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्देहमुच्चितं मन्त्रहीनं भक्तिहीनं महेश्वराय पूजितं मया देवापुरि श्रीमहात्रिपुरसुन्दरी स्वरूपिणि श्रीमहालक्ष्मी देवता सुप्रीता सुप्रसन्ना ओम आपोहिष्टाम जपोत्थान भूषेतरातना बहिर्गदक्षिरेजोगस्य परमूर्तस्य मादे देहनः पुषतेरवमातृहरस्वारङ्गमाम्बवाजस्य क्षजजन्वद आपो जनयराजनः ॐ जातवेदसेतमवामसोमवरापीयतोनिदहादिवेदः सनः परुढदति दुर्गाणि विश्वानाभेव सिन्धुम् दुरितार्जिभिर्मफले सुजुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसे गृहे मनयो मनयो गृहे गृहे मनयः मनयो वसन्ति वसन्ति मनयो मनयो वसन्ति वसन्तदेवानाम् देवानाम् यः कवयो देवानाम् देवानाम् कवयः कवयः पार्थिवासप्रिय आयुष्येन्द्रिये प्रतिष्ठति वर्धन् कृत्वा दुष्टम् ॐ अस्मिताये च गोधाये धनधाये महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं वस्य शतमानं भवतु सदा जप्रहस्य आयुष्येवेन्द्रिये प्रतिष्ठते श्रीमहालक्ष्मी देवता సార్ మీరు ఓకే
సార్ ఒకసారి హలో ఎవ్రీబడి, ఐఎమ్ సూపర్ ఎక్సైటెడ్ టు అనౌన్స్ ద లాంచ్ ఆఫ్ ఆ మూవీ చిత్రలహరి. షూట్ విల్ స్టార్ట్ ద ఫస్ట్ వీక్ ఆఫ్ నవంబర్. హలో ఎవ్రీవన్, ఇవాళ చిత్రలహరి పూజా కార్యక్రమం జరిగిందండి. నవంబర్ 2nd నుంచి షూటింగ్ స్టార్ట్ చేస్తున్నాం అండ్ విషెస్ గుడ్ లక్. థ్యాంక్ యూ.